हरे कृष्ण ओम ज्ञानतिमिरान्धस्य ज्ञानांजन सलाकया चक्षुर उन्मीलितं येन तस्मै श्री गुरुवे नमः नमो विष्णुपदाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सरस्वती देवे कौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्री वसादि गौर भक्तवृंद अहम सर्वस्य प्रभवो मथा सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भाव समन्विताः मच्चिता मत्कत प्राणा बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति चरमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषाम् एवानुकम्पार्थम् अहं मज्ञानजं तमः नाशयामि आत्मभावस्तो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्राणां परमां भवान् पुरुषं शाश्वतं दिव्यं आदिदेवं अजं विभुम् अहो स्वं रास्यः सर्वे देवसी नारदस्तथा आसितो देवलो व्यासा स्वयं चैव ब्रवीसिमि कविं पुराणं मनुसासितारं अनुरणीयमसं अनुस्मरेद्य सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमस परास्तत् त्वमादिदेव पुरुष पुराणस् त्वमास्य विश्वाय परं निधानं वेदसि वेदं च परं च धाम त्वय ततं विश्वमनन्तरूप अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्युगं च संससि यच्छ्रेय एतयोरेकं तन्निब्रूहि सुनिश्चितं श्रीभगवान् उवाच संन्यासस्कर्मयोगश्च निःश्रेयस्स करा उभौ तयोस्तु कर्म संन्यासत् कर्मयोगो विशिष्यते नेयस नित्य संन्यासी यो न दृष्टि न कांक्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगो पृथक् बालः प्रवदन्ति न पण्डिताः एकमपि आस्तित सम्यक् उभयोर्विन्दति फलं यात् सांख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखं माप्तुं मयो गतः योगो युक्तो मुनिर्ब्रह्मा न चिरेण हि गच्छति
yugo yukto vishud atma vijitatma jitendriyah sarva bhutatma bhutatma kurvanapi na lipyati naiva kinchit karumiti yukto mannita tatpavit pashyan srinvan prasanjigran asnan gacchan swapan swasan pralapan vishrajan grahnan unmisan nimmisan api indriyan indriyarthishu vartanta iti dharayan brahmanyadhyaya karmani sangam tyaktva karotiya lipyatena sapapena padma patram ivambhasha kayina manasa buddhya kivalirindriyerapi yoginah karma kurvanti sangam tyaktvatma shuddhaye yukta karma phalam tyaktva shantim apnoti nishtikim ayukta kama karena phale sattu nibhadyati sarva karmani manasa sanyasyasti sukham vasi navadvari puri dehi naiva kurvan na karayan na kartritvam na karmani lokasya shijati prabhu na karma phala samyogam svabhavastu pravartate nadati kasya chit papam na chaiva sukratram vibhu ajnanena vritam jnanam tena mukyanti jantavah jnanena tu tadajnanam yesham nasitam atmanah tesham adityavat jnanam prakashayati tatparam tat buddhayastadatmanas tannishtastatparayanah gacchanti yapunaradrittim jnana nirdhuta kalmashah vidya vinaya sampanni brahmani gavihasthini suni chaiva swapaki cha panditah samadarshinah ihaiva terjitah sargo yesham samye stitam manah nirdosham hi samam brahma tasmad brahmani te stitah na prahashit priyam prapya no vijit prapya cha priyam stira buddhira samudho brahma vid brahmani स्थितः जय गोविंद नान्यं वदामि न श्रोणोमि न चिन्त्यामि नान्यं स्मरामि न भजामि न च आश्रयामि कृष्ण त्वदीय चरणाम्बुजामन्तरेण श्री श्रीनिवास पुरुषोत्तम तेहि दास्यम् गोवर्धन धरं वन्दे गोपालं गोपरूपिणं गोकुलोत्सवम् ईशानं गोविन्दं गोपिकाप्रियं हरे कृष्णा